ब्रह्मणे भूर्भुवस्व स्वाहा प्रपन्न गायत्री देवी ओं भुवं भुवं स्वहं महं जनं तपं सत्यहं लोकतच्च पितृवरेण्यं भर्गो देवस्य धीमहि धियो प्रचोदयात् परदसुसवद आपज्योतिरसमृतः ब्रह्मणे भूर्भुवस्व स्वाहा प्रपन्न गायत्री देवी तज्जलेन आचमनीयं कृत्वा दक्षिणे तयमादाय वामेण धारयित्वा ओम पुनर्दक्षिणहस्तेन बातुर उंचटा डाव्या हात पुढे आणि डाव्या हात पाय घेऊन तो ब्रह्मणे नमः। पैसे लिहू दे। विष्णवे नमः। कृष्ण नमः। महेश्वराय हस्तं प्रक्षाल्य भूर्भुवस्व प्रथमत्वं तदमजामहे शरीरशुद्धिं कृत्वा ओम अपवित्र पवित्रस्य मन्त्रस्य वामदेव ऋषिः श्री विष्णुदेवता शरीर पवित्रकरणे विनियोगः। ओम अपवित्र अपवित्र वा सर्वागस्तगस्तोऽपि वा जस्मरत् पुण्डरीकाख्यहं सर्वायाभ्यन्तरे शुद्धिः सर्वपापहरो हरि सर्वदुःखहरो हरि सर्वक्लेशहरो हरि। ओम वटुमन्त्रस्य तृणदेव ऋषिः गायत्री छन्दवटरुद्रदेवता ओं विजङ्गमं शक्ति मम यजमानस्य परिगोत्रादिः शुक्लगोत्रस्य व्रजनाम्ने ब्रह्मण्यं तस्य सहपत्नीः रूपादेवीनां तस्य रव्यादिनवग्रहदशादशखण्डननिमित्त्यर्थस्तु नवीन प्रसाद प्रतिष्ठा कर्म समये सूर्यपूजन हव्यन कर्म समये वटुधारण विनियोगः। ओं ह्रीं क्लीं वटुकभैरवाय नमः। ततः चन्दनधारणः। ओं चन्दनस्य महापुण्यं पवित्रं वपनाशनः आपदा हरते नित्यः लक्ष्मीः तिष्ठन्ति सर्वदा। चन्दनस्य महापुण्यं पवित्रं वपनाशनः आपदा हरते नित्यः लक्ष्मीः तिष्ठन्ति सर्वदा इति चन्दनधारणं समर्पयामि। ओं भूर्भुवस्व चन्दनस्य महापुण्यं पवित्रं वपनाशनम् आपदा हरते नित्यः लक्ष्मीः तिष्ठन्ति सर्वदा। सिन्धोरिव प्रार्थने शुभाशुभ्रातप्रेम्यः व्रतयन्तु भावृतश्रद्धारसेन वाजिः काष्ठारभिन्नवभिपिन्नभिपानमानहं विष्णु भूर्भुवस्व विष्णुपुण्डरीकाख्य नमः विष्णुनमरित्यादि एवं पूर्वगतविधिविशेषणविशिष्टायाः पुण्याहं पुण्यतिथौ गोत्रस्य भूर्भुवस्व।